प्रियप्रेक्षकाः, अत्र श्रीमद्वेदव्यासेन विरचितायाः भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायात् समुद्धृतः 14तमः श्लोकः अहमत्र पाठयामि। मात्रास्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्याः तान् तितिक्षस्व भारत। अथ श्लोकस्य अस्य पदच्छेदः। मात्रास्पर्शाः तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनः अनित्याः तान् तितिक्षस्व भारत। अनन्तरं श्लोकस्य अस्य अन्वयः। हे कौन्तेय, मात्रास्पर्शाः तु शीतोष्णसुखदुःखदाः आगमापायिनः अनित्याः अतः तान् हे भारत तितिक्षस्व। अनन्तरं श्लोकस्य अस्य सारांशश्च वयं चर्चां कुर्मः। भो कुन्तीपुत्र, श्रोत्रादि इन्द्रियाणां शब्दादिविषयसम्बन्धहेतुना तस्मात् सम्बन्धात् शीतोष्णसुखदुःखादीनि जनयन्ति। एतानि च गतानुगतिकानि अनित्यानि च भवन्ति। अतः हे भारतवंश अर्जुन, एतानि शीतोष्णादीनि सहनीयानि भवन्ति। धन्यवादः।